शिनेश्चराय शान्ताय सर्वाभीष्टप्रदायिने शरण्याय वरेण्याय सर्वेशाय नमो नमः सौम्याय सुरवन्द्याय सुरलोकविहारिणे सुखासनोपविष्टाय सुन्दराय नमो नमः घनाय घनरूपाय घनाभरणधारिणे घनसारविलेपाय कज्योताय नमो नमः मन्दाय मन्दचेष्टाय गुणात्मने मर्चपावनपादाय महेशाय नमू नमः छायापुत्राय सर्वाय चरतूणीरधारिणे चरस्थिरस्वभावाय चञ्चलाय नमो नमः नीलवर्णाय नित्याय नीलाञ्जननिभाय च नीलाम्बरविभूषाय निश्चलाय नमो नमः वेद्याय विधिरूपाय विरोधाधारभूमये वेदास्पदस्वभावाय वज्रदेहाय ते नमः वैराग्याय वीराय वीतरोगभयाय च विपत्परं परेशाय विश्ववन्द्याय ते नमः रुद्रवाहय गूढाय कूर्माङ्गाय कुरूपिणे कुत्सिताय गुणाढ्याय गोचराय नमो नमः अविद्या मूलनाशाय विद्याविद्यास्वरूपिणे आयुष्यकारणाय पदुर्धत्रे च नमः विष्णुभक्ताय वसिने विविधागमवेदिने विधिस्तुत्याय वन्याय विरूपाक्षाय ते नमः वरिष्ठाय गरिष्ठाय वज्राङ्कुशधराय च वरदाभयहस्ताय वामनाय नू नमः ज्येष्ठा समेताय श्रेष्ठाय मितभाषिणे कष्टौ घनशकाय न्य नमः स्तुच्याय स्तोत्रगम्याय भक्तिवस्याय भानवे भानुपुत्राय भूयाय पावनाय नमो नमः धनुर्मण्डलसंस्थाय धनदाय धनुष्मदे तनुप्रकाशदेहाय तामासाय नमून् नमः अशेषजनवल्जाय विशेषफलदायिने वशीकृतजनेशाय पशूनां पतये नमः केचराय खगेशाय घननीलाम्बराय च काठिन्यमानसायार्य गणस्तुच्यायते नमः नीलच्छत्राय नित्याय निर्गुणाय गुणात्मवे निरामयाय निन्द्राय वन्दनीयाय ते नमः धीराय दिव्यदेहाय दीनार्तिहरणाय च दैन्यनाशकराय गण्याय ते नमो नमः क्रूराय क्रूरचेष्टाय कामक्रोधधराय च कलत्रपुत्रशत्रुत्वा कारणाय नमो नमः परिपोषितभक्ताय परभीतिहराय च भक्तसङ्घमनोभीष्टफलदाय नमो नमः इत्थं शनैश्च दशेजौ नाम्ना नष्टोत्तरं प्रत्यहौ प्रजापं दीर्घमायुरवाप्नुयात् शनिश्चराय शान्ताय सर्वाभीष्टप्रदायिने शरण्याय वरेण्याय सर्वेशाय नमो नमः सौम्याय सुरवन्द्याय सुरलोकविहारिणे सुखासनोपविष्टाय सुन्दराय नमो नमः घनाय घनरूपाय धना घनाभरणधारिणे घनसारविलेपाय कज्योताय नमू नमः मन्दाय मन्दचेष्टाय महनीयगुणात्मने मत्स्य पावनपादाय महेशाय नमू नमः छायापुत्राय सर्वाय शरतूणीरधारिणे चरस्थिरस्वभावाय चञ्चलाय नमो नमः नीलवर्णाय नित्याय नीलाञ्जननिभाय नीला च नीलाम्बरविभूषाय निश्चलाय नमू नमः वेद्याय विधिरूपाय विरोधाधारभूमये वेदास्पदस्वभावाय वज्रदेहाय ते नमः वैराग्याय वीराय वितरोगभयाय च विपत्परं परेशाय विश्ववन्द्याय ते नमः रुध्रवाहय गूढाय कूर्माङ्गाय कुरूपिणे कुत्सिताय गुणाढ्याय गोचराय नमो नमः अविद्यामूलनाशाय विद्यास्वरूपिणे आयुष्यकारणाय पदुर्धत्रे च नमो नमः विष्णुभक्ताय वसिने विविधागमवेदिने विधिस्तुत्याय वन्याय विरूपाक्षाय ते नमः वरिष्ठाय गरिष्ठाय वज्राङ्कुशधराय च वरदाभयहस्ताय वामनाय नमो नमः ज्येष्ठा श्रेष्ठाय मितभाषिणे कष्टौ घनाशकाया पुष्टिराय नमो नमः स्तुत्याय स्तोत्रगम्याय भक्तिवस्याय भानवे भानुपुत्राय भूयाय पावनाय नो नमः धनुर्मण्डलसंस्थाय धनदाय धनुष्मदे तनुप्रकाशदेहाय तामासाय नू नमः अशेषजनभुजाय विशेषफलदायिने वशीकृतजनेशाय पशूनां पतये नमः <laughs> केचराय खगेशाय घननीलाम्बराय च काठिन्यमानसायार्य गणस्तुत्याय नमः <laughs> नीलच्छत्राय नित्याय निर्गुणाय गुणात्मवे निरामयाय निञ्जाय वन्दनीयाय ते नमः धीराय दिव्यदेहाय दीनार्तिहरणाय जा दैन्यनाशकराय आर्यजनगण्याय ते नमो नमः क्रूराय क्रूरचेष्टाय कामक्रोधधराय च कलत्रपुत्रशत्रुत्वा कारणाय नमो नमः परिपोषितभक्ताय परभीतिहराय च भक्तसङ्घमनोभीष्टफलदाय नमो नमः इच्छं शिनेश्च दशेजौ नाम्नामष्टोत्तरं प्रत्यहौ प्रजापं दीर्घमायुरवाप्नुयात् शिनिश्चराय शान्ताय सर्वाभीष्टप्रदायिने शरण्याय वरेण्याय सर्वेशाय नमो नमः सौम्याय सुरवन्द्याय सुरलोकविहारिणे सुखासनोपविष्टाय सुन्दराय नमो नमः घनाय घनरूपाय धना घनाभरणधारिणे घनसारविलेपाय कज्योताय नमो नमः मन्दाय मन्दचेष्टाय महनीय मर्च्यपावनपादाय महेशाय नमू नमः छायापुत्राय सर्वाय शरतूणीरधारिणे चरस्थिरस्वभावाय चञ्चलाय नमू नमः नीलवर्णाय नित्याय नीलाञ्जननिभाय च नीलाम्बरविभूषाय निश्चलाय नमू नमः वेद्याय विधिरूपाय विरोधाधारभूमये वेदास्पदस्वभावाय वज्रदेहाय ते नमः वैराग्यदाय वीराय वीतरोगभयाय च विपत्परं वी परेशाय विश्ववन्द्यायते ते नमः वृद्धवाहय गूढाय कूर्माङ्गाय कुरूपिणे कुत्सिताय गुणाढ्याय गोचराय नमो नमः अविद्यामूलनाशाय विद्याविद्यास्वरूपिणे आयुष्यकारणाय पदुर्धत्रे च नमो नमः विष्णुभक्ताय वसिने विविधागमवेदिने विधिस्तुत्याय वन्याय विरूपाक्षाय ते नमः वरिष्ठाय गरिष्ठाय वज्राङ्कुशधराय च वरदाभयहस्ताय वामनाय नमो नमः ज्येष्ठा समेताय श्रेष्ठाय मितभाषिणे कष्टौ घनाशकाय न्या नमो नमः स्तुत्याय स्तोत्रगम्याय भक्तिवस्याय भानवे भानुपुत्राय भूयाय पावनाय नू नमः धनुर्मण्डलसंस्थाय धनदाय धनुष्मदे तनुप्रकाशदेहाय तामासाय नू नमः अशेषजनवल्जाय विशेषफलदायिने

क्रूराय क्रूरचेष्टाय कामक्रोधधराय च कलत्रपुत्रशत्रुत्वा कारणाय नमू नमः परिपोषितभक्ताय परभीतिहराय च भक्तसङ्घमनोभीष्टफलदायनमू नमः इच्छं शनैश्च दशेजौ नाम्ना नष्टोत्तरं शतं प्रत्यहं प्रजापं दीर्घमायुरवाप्नुयात् इति शनि सम्पूर्णम्